नमस्कारः। स्वागतमत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि ज्योतिः। सम्प्रति अद्यतनवार्ताः। अखिल भारतीय अन्ना द्रविड मुनेत्र कडगम दलस्य नेत्री जे जयललिता पञ्चमवारं तमिलनाडोः मुख्यमन्त्रिपदाय अद्य शपथं ग्रहीष्यति। तस्याः सिंहासनारोहण प्रक्रियां प्रशस्तीकुर्वता मुख्यमन्त्रिणा ओ पन्नीरसेल्वम इत्यनेन पदत्यागः कृतः। एतदनन्तरमेव जयललिता विधायकदलस्य नेतृपदाय चिता। राजभवनेन विज्ञापिते एकस्मिन् पत्रके कथितमस्ति यत् शपथग्रहण समारोहः प्रातः 11 वादने समायोजयिष्यते। जयललितया साकम् अन्येपि 28 मन्त्रिणः शपथं ग्रहीष्यन्ति। मोदी प्रशासनस्य वर्षमेकं पूर्णत्वं याति। नवदिल्ल्यां पत्रकार जागता सम्भाषमाणेन वित्तमन्त्रिणा अरुण जेटली इत्यनेन प्रतिपादितं यत् राष्ट्रे गतैकवर्षावधौ भ्रष्टाचार विरहित प्रशासनस्य प्रवर्तनं राष्ट्रिय लोकतान्त्रिक संयुतेः सर्वाधिकं महत्वपूर्णम् अवदानं वर्तते। वर्षपूर्वं देशे नैराश्यं परिलक्ष्यते स्म, परं तत् साम्प्रतं विलुप्तिं गतम्। विगते एकस्मिन् वर्षे जगति भारतस्य सम्मानं सुस्थापितम्। तेन भणितं यत् प्रशासनेन दरिद्रेभ्यः जनधन योजनायाः अन्तर्गतं विविध सामाजिक सुरक्षा योजनान्तर्गतं च लाभः प्रदत्तः। वित्तमन्त्रिणा इदमपि प्रतिपादितं यत् नूतनेन विधिनियमेन अवैधधन सञ्चयं निरोद्धुं केन्द्रप्रशासनेन यथोचितं पदक्षेपः कृतोऽस्ति। अवैधधन प्रकरणं लोकसभा निर्वाचनावधौ देशे परिव्याप्तमासीत्। केन्द्र प्रशासनेन जनभावनाः अंगीकुर्वता मन्त्रिपरिषदः प्रथमोपवेशने एव विशिष्टान्वीक्षण दलमेकं संघटितम्। प्रस्तुतमस्ति अस्मिन् विषये एव एकं विशिष्टं विवरणम्। केन्द्रे शासन विरचनानन्तरं मोदी प्रशासनेन अवैध धन विषयाय प्राथम्यं प्रदत्तमस्ति। प्रशासनम् अस्मिन् विषये एतादृक् संवेदना संवलितमासीत् यत् शपथग्रहणानन्तरमेव मन्त्रिपरिषदः प्रथमोपवेशने अवैधधन विषये विशिष्टान्वीक्षण दलमेकं विरचितम्। विदेशे सञ्चितस्य अवैधधनस्य सन्दर्भे यथोचितं कार्यविधिं प्रवर्तयितुम् अस्माभिः सर्वोच्चन्यायालयस्य आदेशमाधृत्य विशिष्टान्वीक्षण दलमेकं विरचितमस्ति। अवैधधनस्य पुरातन प्रकरणस्य अन्वीक्षणाय विरचितेन विशिष्टान्वीक्षण दलेन अन्वीक्षणं परिणतिं प्रापितमस्ति। एतदनन्तरमेव केन्द्रप्रशासनेन अवैधधनाय कठोरतमां योजनां पुरस्कुर्वता गृहाभ्यन्तरे विदेशे च प्रयासः सबलीकृतः। विदेशे सञ्चिताय अवैधधनाय विधिनियमः एकः विनिर्मितः। अस्य विधिनियमस्य अन्तर्गतम् अवैधधनसञ्चये दोषिणे सश्रमं कारावासस्य 10 वर्षीयं प्रावधानं सुनिश्चितम्। अनेन साकमेव प्रशासनेन गृहाभ्यन्तरे अवैधधनसञ्चयं नियन्त्रयितुं नाम विरहितं निर्गमनमाधृत्य विधेयकमेकं संसदे प्रस्तुतमस्ति। ब्लैक मनी को स्क्वीज अवैधधनं न्यूनीकर्तव्यम्। गृहाभ्यन्तरीणे अवैधधन संदर्भेऽपि वित्त विधेयके उल्लेखो वर्तते। अवैधधन विधेयकं स्वीकृतमस्ति। अस्य सूचना समुद्घोषणावधिश्च शीघ्रमेव समुद्घोषयिष्येते। नाम विरहितं निर्गमनम् अधिकर्तुं विधिनियमः संसदि प्रस्तुतोऽस्ति। अयमेव अवैधधन सञ्चयं नियन्त्रयिष्यति। प्रशासनेन करचौराः विदेशी बैंकेषु च सञ्चितावैधधनानि अपि दार्ढ्येन नियन्त्रितानि। केन्द्र प्रशासनेन एतद्विरुध्य त्वरितमेव दण्डविधानस्य निर्णयः कृतोऽस्ति। एवमेव स्विट्जरलैंड प्रभृतिषु देशेषु यत्र बैंकेषु सर्वाधिकं धनं सञ्चितमस्ति धनावापनाय प्रयासः समारब्धोऽस्ति। अमेरिका प्रभृतिभिः कैश्चित् देशैः साकं सन्धिपत्रमेकं हस्ताक्षरितं येन अवैधधनस्य विषये परस्परं सूचनायाः वितरणं भवेत्। G20 इति 20 देशानां मञ्चे स्वयमेव प्रधानमन्त्रिणा अवैधधन प्रकरणं परिचर्चितम्। देशसमूहस्योपवेशने च एतद्विरुध्य प्रस्तावः अङ्गीकृतः। अनुमीयते यत् गृहाभ्यन्तरीण व्यूहात् आन्ताराष्ट्रिय मञ्चं यावत् अवैधधन सञ्चयं नियन्त्रयितुं यत् प्रयासः क्रियते शीघ्रमेव तस्य परिणामोऽपि अवाप्स्यते एव। वार्ताः डीडी न्यूज इति।
रेल विभागीय मन्त्रिणा सुरेश प्रभुना द्रुततम रेलयानस्य परिचालनाय निर्णीतमस्ति। डीडी न्यूज इत्यनेन साकम् एकस्मिन् साक्षात्कारे रेलमन्त्रिणा निगदितं यत् मुम्बई अहमदाबाद रेलमार्गाय जापानस्य निर्माणी समवायः अस्मिन् विषये सर्वेक्षणं करोति। दिल्ली चेन्नई मार्गाय चीनस्य साहाय्यम् अपेक्षते। अयं साक्षात्कारः अद्य रात्रौ 8:30 रविवासरे च 10:30 डीडी न्यूज इति प्रसारण केन्द्रे द्रष्टुं पार्यते। साम्प्रतम् एका विशिष्टा सूचना। डीडी न्यूज इत्यनेन सहायक संस्कृत संपादक, संस्कृत प्रवाचक, संस्कृत वार्ताहर पदेभ्यः आवेदनानि आमन्त्र्यन्ते। एतानि पूर्णतः अस्थायि पदानि विद्यन्ते। एतद् विषयकम् अधिकं विवरणं www.ddinews.gov.in इति अन्तर्जालात् अधिगन्तुं शक्यते। अस्य मासस्य 29 दिनाङ्कः आवेदनार्थम् अन्तिमो दिवसः अस्ति। अनेन सह एव सम्पन्नतामाप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।